रवेन्द्रः गोस्वकर्म बन्धानुरूपफलपादनपाचनोति कर्माणि निर्दहति किन्तु च भक्तिबाधां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहज प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चित्य तस्य सदृशं तरुमापुरे गोविन्दमादिपुरुषं तमहं भजामि यः कान्तः परमपुरुषः कल्पतरुः द्रुमा भुवि चिन्तामणि गणमयी तोयममृतं कथागानं नाट्यं गमनम् अभिवंसी प्रियसखी चिदानन्दं ज्योतिः परमभीतदास्वादमपि च त्रशीलाब्धि शपति सुरभिश्च महान् निमेषार्धाख्यो वा व्रजति नहि यत्रापि समयः भजे श्वेतद्वीपं तमहं इह गोलोकनित्यं विदन्तस्ते सन्तः क्षितिविरलचारकलीमहे हरे कृष्णा कृष्ण कृष्ण हरे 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 राम